कामाक्षि मातर् नमस्ते कामदानैकदक्षे स्थिते भक्तपक्षे कामाक्षि मातर् नमस्ते कामारिकान्ते कुमारी कालकालस्य भर्तुकरे दत्तदत्ते कामाय कामप्रदात्री कामकोटिस्थ पूज्ये गिरं देहि मह्यम् कामाक्षि मातर् नमस्ते श्रीचक्रमध्ये वसन्ति भूतरक्षपिशाचादिदुष्टान् हरन्ति श्रीकामकोट्यान् ज्वलन्ति कामहीनैः सुगम्याम् भजे देहि वाचम् कामाक्षि मातर् नमस्ते इन्द्रादिमान्ये सुधान्ये ब्रह्म विष्णुआदिवन्द्ये गिरीन्द्रस्य कन्ये मान्या न मन्ये त्वदन्या मानिताङ्घ्रिम् मुनीन्द्रैर्भजे मातरम् त्वाम् कामाक्षि मातर् नमस्ते सिंहाधिरूढे नमस्ते साधु कृत्पद्ममूढे हताशेषमूढे रूढम् हरत्वम् गदम् मे कण्ठशब्दम् दृढम् देहि वाग्वादिवित्वम् कामाक्षि मातर् नमस्ते कल्याणदात्रीम् जनित्रीम् कञ्चपत्राभनेत्राम् कलानाथवक्त्राम् श्रीस्कन्दपुत्राम् सुभद्राम् सच्चरित्राम् शिवे त्वाम् भजे देहि वाचम् कामाक्षि मातर् नमस्ते भक्त्या कृतम् स्तोत्ररत्नम् दीक्षितानन्तरामेण देवी प्रसादात् नित्यम् पठेद्भक्तिपूतम् तस्य सर्वार्थसिद्धिर्भवेदेव नूनम् कामाक्षि मातर् नमस्ते कामदानैकदक्षे स्थिते भक्तपक्षे कामाक्षि मातर् नमस्ते।